श्रीगुरुभ्यो नमः हरिः ओम्। श्रीगुरुभ्यो नमः हरिः ओम्। श्रीगुरुभ्यो नमः हरिः ओम्। नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः। नम उगणाभ्यस्त्रगंहतीभ्यश्च वो नमः। नम उगणाभ्यस्त्रगंहतीभ्यश्च वो नमः। नम उगणाभ्यस्त्रगंहतीभ्यश्च वो नमः। नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः। नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः। नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमः सेनाभ्यस्सेनानिभ्यश्च वो नमः। नमः सेनाभ्यस्सेनानिभ्यश्च वो नमः। नमः सेनाभ्यस्सेनानिभ्यश्च वो नमः। नमः क्षत्रभ्यः सङ्गृहीतृभ्यश्च वो नमः। नमः क्षत्रभ्यः सङ्गृहीतृभ्यश्च वो नमः। नमः क्षत्रभ्यः सङ्गृहीतृभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नमो मृगयुभ्यश्वनिभ्यश्च वो नमः। नमो मृगयुभ्यश्वनिभ्यश्च वो नमः। नमो मृगयुभ्यश्वनिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च। नमो भवाय च रुद्राय च। नमो भवाय च रुद्राय च। नमः शर्वाय च पशुपतये च। नमः शर्वाय च पशुपतये च। नमः शर्वाय च पशुपतये च। नमो नीलग्रीवाय च शितिकण्ठाय च। नमो नीलग्रीवाय च शितिकण्ठाय च। नमो नीलग्रीवाय च शितिकण्ठाय च। नमः कपर्दिने च व्युक्तकेशाय च। नमः कपर्दिने च व्युक्तकेशाय च।
नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो गिरिशाय च शिपिविष्टाय च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो मेढुष्टमाय चेषुमते च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो बृहते च वर्षीयते च नमो बृहते च वर्षीयते च नमो वृद्धाय च समृद्धने च नमो वृद्धाय च समृद्धने च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नम आशवे च जिराय च नम आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः शीघ्रियाय च शीभ्याय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम ऊर्म्याय च वस्वन्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः स्रोतस्याय च द्वीप्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो ज्येष्ठाय च कनिष्ठाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः पूर्वजाय च परजाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो मध्यमाय च पगल्भाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमो जघन्याय च बुद्धियाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो याम्याय च क्षेम्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नम उर्वर्याय च खल्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमः श्लोक्याय च वसान्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमो वन्याय च कक्ष्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः श्रवाय च प्रतिश्रवाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नम आशुषेणाय चाशुरथाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमः शूराय चावभिन्दते च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो वर्मिणे च वरोधिने च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमो बिल्मिने च कवचिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमः श्रुताय च श्रुतसेनाय च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुन्दुभ्याय च हनन्याय च
नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धृष्णवे च प्रमृषाय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो दूताय च प्रहिताय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमो निषङ्गिणे चेषु धिमते च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेशवे च युधिने च नमस्तीक्ष्णेशवे च युधिने च नमस्तीक्ष्णेशवे च युधिने च नमस्वायुधाय च सुधन्वने च नमस्वायुधाय च सुधन्वने च नमस्वायुधाय च सुधन्वने च नमस्रुत्याय च पथ्याय च नमस्कृत्याय च पथ्याय च नमस्कृत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः काट्याय च नीप्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमः सूद्याय च सरस्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमः कोप्याय च वट्याय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो मेघ्याय च विद्युत्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नम ईध्रियाय च तप्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वात्याय च रेश्म्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमो वास्तव्याय च वास्तुपाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः ताम्राय च रुणाय च नमः ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः शङ्गाय च पशुपतये च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नम उग्राय च भीमाय च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमो वृक्षेभ्यो हरिकेशेभ्यः नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमस्ताराय नमः शम्भवे च मयो भवे च नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूर्याय च नमस्तीर्थ्याय च कूर्याय च नमस्तीर्थ्याय च कूर्याय च नमः पार्याय च वार्याय च नमः पार्याय च वार्याय च
नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाद्याय च नम आतार्याय च लाद्याय च नम आतार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः षष्ट्याय च फेन्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः सिकत्याय च प्रवाह्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नम इरिण्याय च प्रपथ्याय च नम इरिण्याय च प्रपथ्याय च नमः किगंशिलाय च क्षयनाय च नमः किगंशिलाय च क्षयनाय च नमः किगंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः कपर्दिने च पुलस्तये च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमो गोष्ठ्याय च गृह्याय च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमस्तल्प्याय च गेह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमः काट्याय च गह्वरेष्ठाय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमो हृदयाय च निवेष्ट्याय च नमो हृदयाय च निवेष्ट्याय च नमः पागं सव्याय च रजस्याय च नमः पागं सव्याय च रजस्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमः शुष्क्याय च हरित्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमो लोप्याय चोलप्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नम ऊर्व्याय च सोर्म्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमः पर्ण्याय च पर्णशद्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च भिघ्नते च नमोपगुरमाणाय च भिघ्नते च नमोपगुरमाणाय च भिघ्नते च नम आखिदते च प्रखिदते च नम आखिदते च प्रखिदते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यः नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यः नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यः नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यः नम आनिर्हतेभ्यो नम आमीवत्केभ्यः नम आनिर्हतेभ्यो नम आमीवत्केभ्यः नम आनिर्हतेभ्यो नम आमीवत्केभ्यः हरिः ॐ हरिः ॐ हरिः ॐ